नमो भगवते वासुदेवाय। तृतीयस्कन्धः अध द्वात्रिशतमोऽध्यायः। कपिल उवाच अधयो गृहमेधीयान् धर्मानेवावसन् गृहे काममर्थं च धर्मान् स्वान् दोग्धिभूय पिपर्तितान् स चापि भगवद्धर्मात् काममूढपराङ्मुखः यजते क्रतुभिर्देवान् पितृंश्च श्रद्धयान्वितः तज्श्रद्धया क्रान्तमतिः पितृदेवव्रतः पुमान् गत्वा चान्द्रमसं लोकं सोमपापुनरेष्यति यदा चाकीन्द्रशय्यायां शेते नन्दासनो हरिः तदा लोकालयं यान्ति त एते गृहमाधिनाम् ये स्वधर्मा न दुह्यन्ति धीरा कामार्थहेतवे निसङ्गान्यस्तकर्माणः प्रशान्ता शुद्धचेतसः निवृत्तिधर्मनिरता निर्ममा निरहङ्कृताः स्वधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा सूर्यद्वारेण ते यान्ति पुरुषं विश्वतोमुखं परावरेशं प्रकृतिम् अस्योपत्यन्तभावनं द्विपरार्थावसाने यः प्रलयो ब्रह्मणस्तु ते तावदध्यासते लोकं परस्य परचिन्तकाः क्ष्माभो नलानिलवियं मन इन्द्रियार्थ भूतादिविपरिवृतं प्रतिसञ्जिहीर्षुः अव्याकृतं विशदि यर्हि गुणत्रयात्मा कालं पराख्यमनुभूय परस्वयंभूः एवं पर्येद भवन्तमनुप्रविष्टां ये योगिनाजिदमरुन्मनसो विरागाः तेनैव सागममृतं पुरुषं पुराणं ब्रह्मप्रधानमुपयान्त्य गदाभिमानाः अधं तं सर्वभूतानां यत्पत्नेषु कृतालयं श्रुतानुभावं शरणं व्रजभावेन भामिनिः आद्यस्थिरच्चरणां यो वेदगर्भः सहर्षिभिः योगेश्वरैकुमाराद्यै सिद्धैरोगप्रवर्तकैः भेददृष्टाभिमानेन निसङ्गेनाभिकर्मणा कर्तृत्वात् सगुणं ब्रह्म पुरुषं पुरुषर्षभं सत्संसृत्य पुनः काले कालेनेश्वरमूर्तिना जादे गुणव्यधिकरे यथा पूर्वं प्रजायते ऐश्वर्यं पारमेष्ट्यं च तेऽपि धर्मभिनिर्मितं निषेव्य पुनरायान्ति गुणव्यधिकरे सति ये त्विहासक्तमनसः कर्मसु श्रद्धयान्विताः कुर्वन्त्यप्रतिषिद्धानि नित्यान्यपि च कृत्स्नः रजसा कुण्डमनसः कामात्मनो जितेन्द्रियाः पितॄन् यजन्त्यनुदिनं गृहेष्विभिरिताशयाः त्रैवर्गिकास्ते पुरुषा विमुखा हरिमेधसः कथायां कथनीयोरुर्विक्रमस्य मधुद्विषः नूनं दैवेन विकता ये चाच्युतकथासुधां हित्वा शृण्वन्त्य सद्गादाः पूरिशमिव विद्भुजः दक्षिणेन पधार्यम्यः पितृलोकं व्रजन्ति ते प्रजामनुप्रजायन्ते श्मशानान्तक्रियाकृतः ततस्ते क्षीणसुकृताः पुनर्लोकमिमं सति पतन्ति विवशादेवैः सद्यो विभ्रंशितोदयाः तस्मात्मं सर्वभावेन भजस्व परमेष्ठिनं तद्गुणाश्रयया भक्त्या भजनीयपदाम्बुजं वासुदेवे भगवती भक्तियोगप्रयोजितः जनयत्याशु वैराग्यं ज्ञानं यद्ब्रह्मदर्शनं यदास्य चित्तमर्थेषु समेषीन्द्रियवृत्तिभिः न विघ्राणादिवैषम्यं प्रियमप्रियमित्युत सतदैवात्मनात्मानं निसङ्गं समदर्शनं हेयोपादेयरहितं आरूढं पदमीक्षते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वरः पुमान् दृश्यादिभिः पृथग्भावैर्भगवानेक ईयते
एतावानेव योगेन समग्रेणेकयोगिनः युज्यत्येभिदतो ह्यर्थो यतः सङ्गस्तु कृत्सनः ज्ञानमेकं पराचीनैः इन्द्रियैर्ब्रह्मनिर्गुणम् अवभ्यात्यर्थरूपेण भ्रान्त्या शब्दादिधर्मिणाम् यदा मकानसंरूप स्त्रिवृत्पञ्चविधस्वराट् एकादशविधत्तस्य विपुरन्दं जगद्यतः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मानि संगो विरक्त्या परिपश्यति इत्येतत् कथितं गुर्वि ज्ञानं तद्ब्रह्मदर्शनं येनावबुध्यते तत्त्वं प्रकृते पुरुषस्य च ज्ञानयोगश्च मन्निष्ठो नैर्गुण्यो भक्तिलक्षणः द्वयोरप्येक एवार्थो भगवच्छब्दलक्षणः यथेन्द्रियै पृथक् द्वारैरर्थो बहुगुणाश्रयः एको नानेयते तद्वद् भगवान् शास्त्रवर्त्मभिः क्रियया क्रतुभिर्नादै तपस्वाध्यानमर्शनैः आत्मेन्द्रिययजेनाभि सन्न्यासेन च कर्मणां योगेन विविधाङ्गेन भक्तियोगेन चैव हि धर्मेणोभयचिह्नेन यः प्रवृत्तिनिवृत्तिमान् आत्मत्वावबोधेन वैराग्येण दृढेन च ईयते भगवानेभिः सगुणो निर्गुणस्वदृक् प्रावोचं भक्तियोगस्य स्वरूपं ते चतुर्विधम् कालस्य च्याव्यक्तगेतार्यो अन्तर्धावति जन्तुषु जीवस्य संसृतिर्बह्विरधिविद्या कर्म निर्मिताः या स्वङ्गप्रविशन्नात्मा न वेद गतिमात्मनः नैतत्खलायोपदिश्येन् न विनीताय कर्हिचित् न स्तब्धाय न भिन्नाय नैव धर्मध्वजाय च न लोलुपायोपदिश्येन्न गृहारूढच्छेदसे नाभक्ताय च मे जातु न मद्भक्तिदिष्वामपि श्रद्धदानाय भक्ताय विनीताय नसूयवे भूतेषु कृतमैत्राय शुश्रूषाभिरताय च बहिर्जातभिरागाय शान्तचित्ताय दीयतां निर्मत्सराय शुचाये यस्याहं प्रेयसां प्रियः य इदं शृणुयादम्ब श्रद्धया पुरुषः सत्कृत् यो वाभिदत्ते मच्चित्तस ह्येति पदबीज मे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने 32 अध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।